हरिः ओम् श्रीगुरुभ्यो नमः हरिः ओम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे सप्तविंशः सर्गः अथ तां रजनीमुष्य विश्वामित्रो महायशः प्रहस्य राघवं वाक्यमुवाच मधुरस्वरम् परितुष्टोऽस्मि भद्रं ते राजपुत्र महायशः प्रीत्या परमया युक्तो ददाम्यस्त्राणि सर्वशः देवासुरगणान्वापि सगन्धर्वोरगान् भुवि यैरमित्रान् प्रसंहाजौ वशीकृत्य जयिष्यसि तानि दिव्यानि भद्रं ते ददाम्यस्त्राणि सर्वशः दण्डचक्रं महद्दिव्यं तव दास्यामि राघव धर्मचक्रं ततो वीर कालचक्रं तथैव च विष्णुचक्रं तथा उग्रं ऐन्द्रं चक्रं तथैव च वज्रमस्त्रं नरश्रेष्ठ शैवं शूलवरं तथा अस्त्रं ब्रह्मशिरश्चैव एषीकमपि राघव ददामि ते महाबाहो ब्रह्मस्त्रम् अनुत्तमम् गदे द्वे चैव काकुस्थ मोदकी शिखरी शुभे प्रदीप्ते नरशार्दूल प्रयच्छामि नृपात्मज धर्मपाशमहं राम कालपाशं तथैव च वारुणं पाशमस्त्रं च ददाम्यहं अनुत्तमम् अशनी द्वे प्रयच्छामि शुष्काद्रे रघुनन्दन ददामि चास्त्रं पैनाकमस्त्रं नारायणं तथा आग्नेयमस्त्रं दयितं शिखरं नाम नामतः वायव्यं प्रथमं नाम ददामि तव चानघ अस्त्रं हयशिरो नाम क्रौञ्चम् अस्त्रं तथैव च शक्तिद्वयं च काकुस्थ ददामि तव राघव कङ्करलं मुसलं घोरं कापालमथ किङ्किणीं वधार्थं रक्षसां यानि ददाम्येतानि सर्वशः वैद्याधरं महास्त्रं च नन्दनं नाम नामतः असि रत्नं महाबाहो ददामि नुवरात्मज गान्धर्वमस्त्रं दयितं मोहनं नाम नामतः
प्रस्वापनं प्रशमनं दध्मी सौम्यं च राघव वर्षणं शोषणं चैव संतापन विलापने मादनं चैव दुर्धर्षं कंदर्पदैतं तथा गांधर्वं अस्त्रं दैतं मानवं नाम नामतः पैशाचमस्त्रं दैतं मोहनं नाम नामतः प्रतीच्छ नरशार्दूल राजपुत्र महायशः तामसं नरशार्दूल सौमनं च महाबलं संवर्तं चैव दुर्धर्षं मौसलं च नृपात्मज सत्यमस्त्रं महाबाहो तथा मायामयं परं सौरं तेजप्रभं नाम परतेजोपकर्षणं सोमास्त्रं शिशिरं नाम त्वाष्ट्रं अस्त्रं सुदारुणं दारुणं च भगस्यापि शीतेषु मथ मानवम् एतान् राममहाबाहो कामरूपान् महाबलान् गृहाण परमोदारान् क्षिप्रमेव नृपात्मज स्थितस्तु प्राङ्मुखो भूत्वा शुचिर्मुनिवरस्तदा ददौ रामाय सुप्रीतो मन्त्रग्रामम् अनुत्तमम् सर्वसंग्रहणं येषां दैवतैरपि दुर्लभं तान्यस्त्राणि तदा विप्रो राघवाय न्यवेदयत् जपतस्तु मुनेस्तस्य विश्वामित्रस्य धीमतः उपस्तुर्महार्हाणि सर्वाण्यस्त्राणि राघवम् ऊचुश्च मुदिता रामं सर्वे प्राञ्जलयस्तदा इमे च परमोदार किङ्किरास्तव राघव यद्यादिच्छसि भद्रं ते तत्सर्वं करवाम वै ततो रामः प्रसन्नात्मा तैरित्युक्तो महाबलैः प्रतिगृह्य च काकुत्स्थः समालभ्य च पाणिना मानसा मे भविष्यध्वमिति तान्यभ्य चोदयत् ततः प्रीतमनारामो विश्वामित्रं महामुनिम् अभिवाद्य महातेज गमनायोपचक्रमे हरिः ॐ श्रीगुरुभ्यो नमः हरिः ॐ इत्यार्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे
सप्तविंशः सर्गः सम्पूर्णम्।